मन्त्रं नो तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि जाने स्तुतिकथा न जाने मुद्रास्ते तदपि जन जाने मातस्त्वदनुसरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणालसदया विधेया शक्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत् क्षन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरला परं तेषां मध्ये विरलररलोऽहं तव सुता मरीयोऽयं समुचितमिदं नो तव शिवे कुपुत्रो जायेद क्वचिदपि कुमाता न भवति जगन्मातर्मातस्तव चरणसेवा न रचिता नवा दत्तं देवि द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत् कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्त्वा देवा विविधविधसेवा कुलतया मया पञ्चाशीतेरधिकमपनीते तु वयसि इदानीं चेन्मातस्तव यदि कृपानापि भविता निरालम्बोलम्बोदरजननिकं यामि शरणम् श्वपाको जल्पाको भवति मधुपाकोपमगिरा निरादङ्कोरङ्को विहरति चिरङ्कोटिगनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदम् जनको जानीते जननि जपनीयं जपविधौ िताभस्माले भो गरलमशनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशो भजति वाणि त्वत्पाणिग्रहणपरिपाटीफलमिदम् न मोक्षस्याकाङ्क्षा न च विभववान् चापि जनये न विज्ञानापेक्षा शशिमुखि सुखे न पुनः अतस्त्वा सैयाचे जननि जननं यातु मम वै मृणानि रुद्राणि शिव भवानीति जपतः नाराधितासि विधिना विविधोपचार चिन्तनपरेर्नघृतं वजोमिः श्यामे त्वमेव यदि किञ्चन मयि दत्से कृपामुचितमम्ब परं तवै